सज्जातं प्रपद्यामि सज्जाताय वै नमो नमः भवे भवे नाति भवे भवः समं भवोद्भवाय नमः शुद्धोदकस्नानं समर्पयामि भग्नास्नापयिष्ये ॐ पवित्रात्मकारिशं तिष्ठारुष्पस्य वाचिनः सुनभिनामुखाः करत्नायोगं चिदारिषत् कतिस्नानं समर्पयामि कतिस्नानानन्तरं शुद्धोदकेन स्नापयिष्ये ॐ वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः नमः फलविकरणाय नमः फलाय नमः फलप्रमथनाय नमः सर्वभूतदमनाय नमः मनोन्मनाय नमः शुद्धोदकस्नानं समर्पयामि कृतेन स्नापयिष्ये ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वत्सवितोत्पुनात्वचित्रेण पवित्रेण वसो सूर्यस्य कृतस्नानं समर्पयामि कृतस्नानानन्तरं शुद्धोदकेन स्नापयिष्ये ॐ अघोरेभ्यो तघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः शुद्धोदकस्नानं समर्पयामि मधुना स्नापयिष्ये ॐ मधुमातारुताय ते मधुच्छरन्ति सिन्धवः पार्वीर्णः सन्तोषदीः मधुरक्तमुतोषसि मधुमत्पार्थिमधुं रजः मधुद्योरस्तु नः पिता मधुमान्यो वनस्पतिर्मधुमान्मस्तसोर्यः हाद्वेर्गावो भवन्तु नः मधुस्नानं समर्पयामि मधुस्नानानन्तरं